श्री षण्मुखस्तोत्रं नारदादिदेवयोगि बृन्दहृन्निकेतनं बर्हिवर्यवाहमिन्दुशेखरेष्टनन्दनं भक्तलोकरोगदुःखपापसङ्गभञ्जनं भावयामि सिन्धुतीरवासिनं षडाननं तारकारिमिन्द्रमुख्यदेव चन्द्रचन्दनादिशीतलाङ्कमात्मभावितम् यक्षसिद्धकिन्नरादिमुख्यदिव्यपूजितं भावयामि सिन्धुतीरवासिनं षडाननम् षडानम्पकाब्जमालतीसुमादिमाल्यभूषितं दिव्यषट्किरीटहारकुण्डलाद्यलङ्कृतं कुङ्कुमादियुक्तदिव्यगन्धपङ्कलेपितं भावयामि सिन्धुतीरवासिनं षडाननम् आश्रिताखिलेष्टलोकरक्षणामराङ्घ्रिपं शक्तिपाणिमच्चुतेन्द्रपद्मसम्भवाधिपं शिष्टलोकचिन्तितादसिद्धिदानलोलुपं भावयामि सिन्धुतीरवासिनं षडाननम् वीरबाहुपूर्वकोटिवीरसङ्गसौख्यदं सूरपद्ममुख्यलक्षकोटिसूरमुक्तिदम् इन्द्रपूर्वधेवसङ्गसिद्धनित्यसौख्यदं भावयामि सिन्धुतीरवासिनं षडाननम् जम्बवैरिकामिनीमनोरथाभिपूरकं कुम्भसम्भवाय सर्वधर्मसारदायकं तम्भवाब्धिपोतमम्बिकेयमासु सिद्धिदं भावयामि सिन्धुतीरवासिनं षडाननं पूर्णचन्द्रबिम्बकोटितुल्यवक्त्रपङ्कजं वर्णनीयसच्चरित्रमिष्टसिद्धिदायकं स्वर्णवर्णगात्रमुग्रसिद्धलोकशिक्षकम् भावयामि सिन्धुतीरवासिनं षडाननम् षडाननं पूर्वजन्मसञ्चिताघसम्भपं तत्परं सर्वधर्मदानकर्मपूर्वपुण्यसिद्धिदं सर्वशत्रुसङ्घभङ्गदक्षमिन्द्रजापतिं भावयामि सिन्धुतीरवासिनं षडाननम् इति श्रीमच्छङ्करभगवतः कृतो तिरुचिन्दू